श्री गणेशाय नमः। श्री गणेशाष्टकम्। यतोऽनन्तशक्तेरनन्तास्य जीवा यतो निर्गुणाद प्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासो जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्ज्वलं च यथा सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमावृक्षसङ्गा सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरायक्षसङ्घा यतश्चारणावारणास्रवापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तिसन्तोषिका स्युः। यतो गणेश यतः कार्यसिद्धि सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽतिकुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्तास्य जीवा यतो निर्गुणाद प्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासो जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्ज्वलं च यथा सागराश्चन्द्रमा व्योमवायुः यतः स्थावरा जङ्गमावृक्षसङ्गा सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरायक्षसङ्घा यतश्चारणावारणास्रवापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तिसन्तोषिका स्युः। यतो गणेश यथा कार्यसिद्धि सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः। यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा स्वर्गलोकाहि नाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽतिकुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तेरनन्तास्य जीवा यतो निर्गुणाद प्रमेया गुणास्ते। यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासो जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता। तथेन्द्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्ज्वलं च यथा सागराश्चन्द्रमा व्योमवायुः। यतः स्थावरा जङ्गमा वृक्षसङ्गा सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरायक्षसङ्घा यतश्चारणावारणास्रवापदाश्च। यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तिसन्तोषिका स्युः। यतो गणेश यथा कार्यसिद्धि सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः। यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा स्वर्गलोकाहि नाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचोऽतिकुण्ठा मनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति। परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः।